ॐ श्रीपुष्पदन्तविरचित शिवमहिम्नः स्तोत्रम्। महिम्नः पारं ते परमविदुषो यत् सदृशी स्तुतिर्ब्रह्मादीनामपि तदवसन्नास्त्वयि गिरः। अथावाच्यः सर्वः स्वमतिपरिणामावधिगृह्णन् ममाप्येष स्तोत्रे हरनिरपवादः परिकरः। अतीतः पन्थानं तव च महिमा वाङ्मनसयो रतव्यावृत्त्यायं चकितमभिधत्ते श्रुतिरपि। सकस्य स्तोतव्यः कतिविधगुणः कस्य विषयः पदे त्वर्वाचीने पतति न मनः कस्य न वचः। मधुस्फीता वाचः परममृतं निर्मितवतस्तव ब्रह्मन् किं वागपि सुरगुरोर्विस्मयपदम्। मम त्वेतां वाणी गुणकथनपुण्येन भवतः पुनार्मित्यर्थेऽस्मिन् पुरमथन बुद्धिर्व्यवसिता। तवैश्वर्य यत्तज्जगदुदय रक्षा प्रलयकृत् त्रयीवस्तु व्यस्तं त्रिषु गुणभिन्नासु तनुषु। अभव्यानामस्मिन् वरदरमणीयां रमणीं विहन्तुं व्याक्रोशिं विदधत इहैके जडधियः। किमिह किं कायः स खलु किमुपायस्त्रिभुवनं किमाधारो धाता सृजति किमुपादान इति च। अतर्कैश्वर्ये त्वय्यनवसरदुःस्थो हतधियः कुतर्कोऽयं कांश्चिन्मुखरयति मोहाय जगतः। अजन्मानो लोकाः किमवयववन्तोऽपि जगताम् अधिष्ठातारं किं भवविधिरनादृत्य भवति। अनीशो वा कुर्याद्भुवनजनने कः परिकरो यतो मन्दास्त्वां प्रत्यमरवरसंशेरत इमे। त्रयी सांख्यं योगः पशुपतिमतं वैष्णवमिति प्रभिन्ने प्रस्थाने परमिदमदः पत्यमिति च। रुचीनां वैचित्र्या त्रिजुकुटिलनानापथजुषां नृणामेको गम्यस्त्वमसि पयसामर्णव इव। महोक्षः खट्वाङ्गं परशुरजिनं भस्मफणिनः कपालं चेति यत्तव वरदतन्त्रोपकरणं। सुरास्तां तां वृद्धिं ददति च भवद्भ्रूप्रणिहितां न हि स्वात्मा रामं विषयमृगतृष्णा भ्रमयति। ध्रुवं कश्चित् सर्वं सकलमपरस्तद्ध्रुवमिदं परो द्रोव्याद्रोव्ये जगति गदति व्यस्तविषये। समस्तेऽप्येतस्मिन् पुरमथनतैर्विस्मित इव स्तुवं चिह्नेमि त्वां न खलु ननु दृष्टा मुखरता। तवैश्वर्ययत्नाद्यदुपरि विरञ्जिर्हरिरदः परिच्छेतुं याता वनलमनलस्कन्दवपुषः। ततो भक्तिश्रद्धा भरगुरुगृणद्भ्यां गिरिशयत् स्वयं तस्ते ताभ्यां तव किमुनुवृत्तिर्न फलति। अयत्नादापाद्य त्रिभुवनमवैरव्यतिकरं दशास्यो यद्बाहुन् वितरणकण्डूपरवशान्। शिरः पद्मश्रेणीरचितचरणाम्भोरुहबलेः स्थिरायास्त्वद्भक्तेस्त्रिपुरहरविस्फूर्जितमिदम्।
अमुष्य त्वत्सेवा समधिगतसारं भुजवनं बलात् कैलासेऽपि त्वदधिवसतो विक्रमयतः अलभ्या पातालेऽप्यलसचलिताङ्गुष्ठशिरसि प्रतिष्ठा त्वय्यासीत् ध्रुवमुपचितो मुह्यति खलः यदृत्थिं सूत्रम्णो वरद परमोच्चैरपि सति मदश्चक्रे बाणः परिजनविधेय त्रिभुवन न तच्चित्रं सम्यग्वरिवसतरि त्वच्चरणयो न कस्याप्युत्पन्ने भवति शिरसत्त्वय्यवनतिः अकाण्ड ब्रह्माण्ड क्षयचकित देवासुरकृपा विधेयस्यासीदस्त्रिनयन विषं संहृतवतः सकल्माषः कण्ठे तव न कुरुते न श्रियमहो विकारोऽपि श्लाघ्यो भुवनभयभङ्गव्यसनिनः असिद्धार्था नैव क्वचिदपि स देवासुरनरे निवर्तन्ते नित्यं जगति जयिनो यस्य विशिखाः स पश्यन्नीश त्वामितरसुरसाधारणमभूत् स्मरः स्मर्तव्यात्मा न हि वशिषुपत्यः परिभवः महीपादाघाताद्व्रजति सहसा संशयपदं पदं विष्णोर्भ्राम्यद्भुजपरिगरुग्णद्ग्रहगधं मुहूर्द्योर्द्योस्तं याज्ञनिपृतजटाताटिततटा जगद्रक्षायै त्वं नटसि ननु वामेव विभूता वियद्व्यापीतारागणगुणितफेनोद्गमरुचिः प्रवाहो वारां यः पृषतलघुदृष्टशिरसिते जगद्द्वीपाकारं जलधिवलयं तेन कृतमीत् यनेन्नेवोन्नेयं घृतमहितदिव्यं तव वपुः रथः क्षोणीयन्ता शतघृतिरगेन्द्रो धनुरथो रथाङ्गे चन्द्रर्को रथचरणपाणिः शर इति दिदक्षोस्ते कोऽयं त्रिपुरतृणमाडम्बरविधिर्विधेयैः क्रीडन्त्यो न खलु परतन्त्राः प्रभुधियः हरिस्ते साहस्रं कमलबलिमादाय पदयोर्यदेकोनेतस्मिन्निजमुदहरन्नेत्रकमलं गतो भक्त्युद्रेकः परिणतिमसौ चक्रवपुषा त्रयाणां रक्षायै त्रिपुरहर जागर्ति जगताम् क्रतो सुप्ते जागर्त्वमसि फलयोगे क्रतुमतां क्वकर्म प्रध्वस्तं फलति पुरुषाराधनमृते अतस्त्वां सम्प्रेक्ष्य क्रतुषु फलदानप्रतिभुवं श्रुतो श्रद्धां बद्ध्वा दृढपरिकरः कर्मसु जनः क्रिया दक्षो दक्षः क्रतुपतिरधीशस्तनुभृताम् ऋषीणां मार्त्विज्यं शरणदसदस्यः सुरगणः क्रतुर्भेषस्त्वत्तः क्रतुफलविधानव्यसनिनो ध्रुवं कर्तुः श्रद्धा विदुरमभिचाराय हि मखः प्रजानाथं नाथ प्रसमभिकं स्वां दुहितरं गतं रोहिद्भूतां विरयमिमृश्यस्य वपुषा धनुष्पाणेर्यातं दिवमपि सपत्रकृतममुं त्रसन्तं तेऽद्यापि त्यजति न मृगव्याधरभसः स्वलावण्याशंसाधृतधनुषमह्नाय तृणवत् पुरप्लुष्टं दृष्ट्वा पुरमथनपुष्पायुधमपि यदि स्त्रैणं देवीयमनिरतदेहार्धघटनात्
दवैति त्वां मद्दावत वरदमुग्धा युवतयः श्मशानेष्वा क्रीडा स्मरहर पिशाचाः सहचराः चिताभस्मालेपः स्रगपिनिकरोटी परिकरः अमङ्गल्यं शीलं तव भवतु नामेवमखिलं तथापि स्मर्तॄणां वरद परमं मङ्गलमसि मनः प्रत्यक्चित्ते सविदमवधायातमरुतः प्ररिष्यद्रोमाणः प्रमदसलिलोत्सङ्गितदृशः यदा लोक्याह्लादं हृद इव निमज्जामृतमयेत् तदन्यस्तस्तत्त्वं किमपि यमिनस्तत्किल भवान् त्वमर्कस्त्वं सोमस्त्वमसि पवनस्त्वं हुतवः त्वमापस्त्वं व्योमस्त्वमुधरणिरात्मा त्वमिति च परिच्छिन्नमेवं त्वयि परिणता बिभ्रतु गिरं न विद्मस्तत्तत्त्वं वयमिह तु यत्त्वं न भवसि त्रयीतिस्त्रो वृत्तिस्त्रिभुवनमथो त्रीनपि सुरा नकाराद्यैर्वर्णैस्त्रिभिरभिदधृत्तीर्ण विकृति तुरीयं ते धाम ध्वनिविरवरुन्धानमणुभिः समस्तं व्यस्तं त्वां शरणद गृह्णात्योमिति पदम् भवः शर्वो रुद्रः पशुपतिरथोग्रः सह महाम् तथा भीमेशानाविति यदभिधानाष्टकमिदम् अमुष्मिन् प्रत्येकं प्रविचरति देवश्रुतिरपि प्रियायास्मे धाम्ने प्रविहितनमस्योऽस्मि भवते नमो नेदिष्ठाय प्रियदवदविष्ठाय च नमो नमः क्षोधिष्ठाय स्मरहरमहिष्ठाय च नमः नमो वर्षिष्ठाय त्रिनयनयविष्ठाय च नमो नमः सर्वस्मै तदिदमिति सर्वाय च नमः बहुलरजसे विश्वोत्पत्तो भवाय नमो नमः प्रबलतमसे तत्संहारे हराय नमो नमः जनसुखकृते सत्त्वोद्रिक्तो मृडाय नमो नमः प्रमहसि पदे निस्त्रैगुण्ये शिवाय नमो नमः कृशपरिणति चेतः क्लेशवश्यं क्वचेदं क्वच तव गुणसीमोल्लङ्घिनी शश्वदित्री इति चकितममन्दीकृत्य मां भक्तिराधात् वरदचरणयोस्ते वाक्यपुष्पोपहारम् असितगिरिसमं स्यात् कज्जलं सिन्धुपात्रे सुरतरुवरशाखालेखनी पत्रमुर्वी लिखति यदि गृहीत्वा शारदा सर्वकालं तदपि तव गुणानाम् ईशपारं न याति असुरसुरमुनीन्द्रैरर्चितस्येन्दुमौलैर्ग्रथितगुणमहिम्नो निर्गुणस्येश्वरस्य सकलगणवरिष्ठः पुष्पदन्ताभिधानो रुचिरमलगुर्वृत्तेः स्तोत्रमेतच्चकार अहरहर नवद्यं धूर्जटेः स्तोत्रमेतत् पठति परमभक्त्या शुद्धचित्तः पुमान्यः स भवति शिवलोके रुद्रतुल्यस्तथात्र प्रचुरतरदनायुः पुत्रवान् कीर्तिमाश्च महेशान्न परो देवो महिम्नो न परा स्तुतिः अघोरान्न परो मन्त्रो नास्ति तत्त्वं गुरो परं दीक्षादानं तपस्तीर्थं ज्ञानं यागादिका क्रिया महिम्नस्तव पाठस्य कलां नार्हन्ति षोडशीम् कुसुमदशननामा सर्वगन्धर्वराजः शिशुशशिधरमौलेर्देवदेवस्य दासः स खलु निजमहिम्नो भ्रष्ट एवास्य रोषात् स्तवनमिदमकार्षीत् दिव्यदिव्यं महिम्नः सुरवरमुनिपूज्यं स्वर्गमोक्षेकहेतुं
पठति यदि मनुष्य प्राञ्जलिर्नान्यचेतः व्रजति शिवसमीपं किन्नरः स्तूयमानः स्तवनमिदममोघं पुष्पदन्तः प्रणीतम् असमाप्तमिदं स्तोत्रं पुण्यं गन्धर्वभाषितम् अनौपम्यं मनोहारी शिवम् ईश्वरवर्णनम् इत्येषा वाङ्मयी पूजा श्रीमच्छङ्करपादयोः अर्पिता तेन देवेशः प्रीयतां मे सदाशिवः तव तत्त्वं न जानामि कीदृशोऽसि महेश्वर यादृशोऽसि महादेव तादृशाय नमो नमः एककालं द्विकालं वा त्रिकालं यः पठेन्नर सर्वपापविनिर्मुक्तः शिवलोके महीयते श्रीपुष्पदन्तमुखपङ्कजनिर्गतेन स्तोत्रेण किल्बिषहरेण हरप्रियेण कण्ठस्थितेन पठितेन समाहितेन सुप्रीणितो भवति भूतपतिर्महेशः श्रीशिवमहिम्नः स्तोत्रः सम्पूर्णम्।